అస్మద్గురుభే నమ సీతారాముల దివ్యపాత పద్మాలకు నమస్కారం చేసుకుంటూ వీడియోలోకి వెళ్ళిపోదాం సుందరకాండ పారాయణ పదిహేనవ సర్గ సర్వదారిద్ర్యాలని పోగొడుతుంది సంపద ఇస్తుంది మనకి ఉన్నటువంటి ఎన్నో రకాలైనటువంటి సమస్యలను పోగొట్టేటటువంటి అద్భుతమైన పదిహేనవ సర్గ మనం నేర్చుకుంటూ చదువుదాం రేపు హనుమత్ జయంతి నుంచి పారాయణ గనక మొదలు పెట్టుకున్నట్లయితే నలభై రోజులు చదవాలి నలభై రోజులలోనే మంచి ఫలితం వస్తుంది మీకు ముందరి నుంచే ఇరవై ఒక్క రోజులకే ఫలితం కనబడడం ప్రారంభమవుతుంది ముందర ప్రార్థనా శ్లోకాలు సంకల్పము పూజా విధానం యథావిధిగా మీరు నిత్య పూజ ఎలా చేసుకుంటారో అలాగే చేసేసుకోండి ప్రార్థనా శ్లోకాల్లో శ్రీరామచంద్రమూర్తివి సీతమ్మ వారివి ఆంజనేయ స్వామి వారివి కూడా ప్రార్థనా శ్లోకాలు ఉండేలాగా చూసుకోండి మీకు తెలియపోతే మన ఛానల్లోనే సంక్షిప్త రామాయణంలో నేను ప్రార్థనా శ్లోకాలు పోస్ట్ చేశాను అవి చదువుకోండి పదిహేనవ సర్గ పారాయణం ఇది ఒక విషయం చెప్పాలనుకుంటున్నాను ఈ అనుష్ ఛందస్సు ప్రతి ఎనిమిదో అక్షరం దగ్గర ఆపాలి లేకపోతే మొత్తం అంతా ఒకేలా చదవాలి ఒక్కొక్క శ్లోకాన్ని కలిపి చదువుతున్నారు ఒక్కొక్క శ్లోకాన్ని విడదీసి చదువుతున్నారు అలా కాకుండా నియమబద్ధంగా ఆ పద్ధతి ప్రకారం చదువుకోవాలన్నమాట అది నేను చూసాను ఒక్కొక్కసారి మూడేసి అక్షరాల దగ్గర విడగొట్టేస్తున్నారు అలా చదవకూడదు అనుష్ఠుప్ ఛందస్సులో లో ఉన్నటువంటి पदिहेनो सर्गनि अनुष्ठुन्दो चमाणस्त मैथिली अवेक्षमाणश्च सर्वां तामन्ववैक्षतां सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेताम् सर्वतः समलङ्कृताम् तां सनन्दनसङ्कासाम् मृगपक्षिभिरावृताम् हर्म्यप्रासादसम्बाधाम् कोकिलाकुलनिस्वनाम् काञ्चनोत्पलपद्माभिः वापीभिरुपशोभिताम् बह्वासनकुथोपेताम् बहुभूमिगृहायुताम् सर्वर्तुकुसुमैरम्यां फलवद्भिश्च पादपैः पुष्पितानामशोकानाम् श्रिया सूर्योदयप्रभां प्रदीप्तामिव तत्र स्तः मारुतिः

कर्णिकारैः कुसुमितैः किं सुकैश्च सुपुष्पितैः सदेशः देशः प्रभया तेषाम् प्रदीप्त इव सर्वतः पुन्नागासप्त सप्तपर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः सातकुम्भनिभाः केचित् केचिदग्निशिखोपमाः नीलाञ्जननिभा केचित् नीला के तत्राशोकासहस्रसः नन्दनं विविधोद्यानम् चित्रं चैत्ररथं यथा अतिवृत् मिवाचिन्त्यम् दिव्यं रम्यं श्रियावृतं द्वितीयमिव चाकाशम् पुष्पज्योतिर्गनायुतं पुष्परत्नसितेश्चित्रम् पञ्चमं सागरं यथा सर्वर्तु सर्वर्तुपुष्पैर्निचितम् पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानम् रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहम् पुण्यगन्धं मनोरमम् शैलेन्द्रमिव गन्धाढ्यम् द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः सददर्शाविदूरस्थम् चैत्यप्रासादमुच्छ्रितम् मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरम् प्रवालकृतसोपानम् तप्तकाञ्चनवेदिकम् मुष्णं तमिव चक्षुंषि द्योतमानमिव श्रिया विमलं प्रां सुभावत्वात् hmm. ततो मलिनसंवितां राक्षसीभिः समावृताम् उपवासकृ सां निःस्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ वामलाम् मन्दप्रख्यायमानेन रूपेण रुचिरप्रभाम् सिनद्धाम् धूमजालेन शिखामि वन् पीतेनैकेन संवितां क्लिष्टेनोत्तमवाससा सपं कामनलङ्काराम् विपद्मामिव पद्मिनीं व्रीळितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गारकेणेव पीडितामिवरोहिणी अश्रुपूर्णमुखीं दीना मनसनेन च शोकध्यानपरां दीनाम् नित्यं दुःखपरायणां प्रियं जनमपश्यन्तीं पश्यन्तीं राक्षसीगणम् स्वगणेन मृगीं हीनां स्वगणाभिवृतामिव नीलनागाभयावेण्या जघनम् गतयैकया नीलया नीरदापाये वनराज्यामहीमिव सुखार्हां व्यसनानामकोविदाम् ताम् कोविदाम् समीक्ष्य विशालाक्षीम् अधिकं मलिनां कृशां तर्कयामाससीतेतीं कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणाम् रूपा हि दृष्टा वै तथारूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्व तीं प्रभया देवीं सर्वावितिमिरादिशः तां नीलकेशीं बिम्बोष्ठीम् सुमध्याम् सुप्रतिष्ठिताम् सीतां पद्मपला मन्मथस्य रतिं यथा इष्टाम् सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनाम् नियतामिव तापसीम् निश्वासबहुलाम्भीरुम् भुजगेन्द्रवधूमिव शोकजालेन महता विततेन न राजतीं संसक्तां धूमजालेन शिखामिव विभावसोः स्मृतिमिव सन्दिग्धाम् रुद्धिं निपतितामिव विहतामिव च श्रद्धाम् आसां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव आभूतेनापवादेन कीर्तिं निपतितामिव रामोऽपरोध रक्षो रक्षोहरणकर्षिताम् अबलाम् मृगसाबाक्षीं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणां वदनेना प्रसन्नेन निःस्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मण्डनार्हामण्डितां प्रभां नक्षत्रराजस्य कालमेघैर्वावृतां तस्य सन्दिहे बुद्धिः मुहुः सीतां निरीक्ष्यतु आम्नायानामयोगेन विद्यां प्रसिथिलामि वा दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यथा समीक्ष राजपुत्र ीमनिन्दितां तर्कयामासीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोन्वकीर्तयत् तान्याभरणजालानि शाखासोऽभिन्यलक्षयत् सुकृतौ कर्णवेष्टौ च स्वदंष्ट्रौच सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तान्येवैतानि मन्येऽहं यानि रामोऽन्वकीर्तयत् तत्र यान्यवहीनानि तान्यहं नोपलक्षये यान्यस्यानावहीनानि तानीमानि न संशयः पेतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम् उत्तरेयं न गासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुख्यानि दृष्टानि अनयैवा अनयैवापवित्रानि स्वनवन्ति महान्ति च इदं चिरगृहीतत्वात् वसनं क्लिष्टवत्तरं तथापि नोनं तद्वर्णं तथा श्रीमद्यथेतरत् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि सति यास्य मनसो न प्रणश्यति इयं सायत्कृते रामः चतुर्भिः परितप्यते कारुण्येनानृशंस्येन शोकेन मदनेन च स्त्री कारुण्यात् आश्रितेत्या नृशंस्यतः पत्नी शोकेन प्रियेति मदनेन च अस्यादेव्या यथारूपम् अङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथा तस्येयमसितेक्षणा अस्यादेव्या मनस् तस्मिन् तस्य चास्यां प्रतिष्ठितम् तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामः हीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोकेनावसीदतीम् दुष्करं कृतवान् रामः य इमां मत्तकासिनीं सीतां विना महाबाहुः मुहूर्तमपि जीवति एवम् सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामम् प्रशसंस च प्रभुम् ీమద్ రామాయణ వాల్మీకీ ఆది కావ్యే సుందరకాండే పంచదశ సర్గ్ల సమస్త స్వస్తి